शिवस्यत्यायुक्तो यदि भवति सक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति तनीयां सम्पांसुं तव चरणपङ्केरुहभवं विरिञ्चि सञ्चिन्वन् विरचयति लोकानविकलं वहत्येनं शौरिः कथमपि सहस्रेण शिरसां हरसंश्रुत्यैनं भजति भसितो धूलनविधिम् अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दस्रुतिझरी दरिद्राणां चिन्ता मणिपुरनिका जन्मजलदो निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीष्यभिनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणावेव निपुणो हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीं पुराणादि भूत्वा पुररिपुमभीक्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयन लेह्येन वपुषा मुनीनामप्यन्तः प्रभवति मोहाय महतां धनुः पुष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायो धनरथः तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपां गाते लब्ध्वा जगदिदमनं गो विजयते क्वनत् काञ्चीदामा करिकलभकुम्भस्तननता परीक्षीणा मध्ये परिणतसरेश्चन्द्रवदना धनुर्बाणान् पाशं शृणिमपि ददाना करतलैः पुरस्तादास्ताम्नः पुरमदितुराहो पुरुषिकाः सुधा सिन्धोर्मध्ये सुरविटपिवाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलया भजन्ति त्वां धन्याः कतिचिन्निच चिदानन्दलहरीं महीमूलाधारे कमपि मणिपुरे श्रुतवहम् स्थितं स्वाधिष्ठाने श्रुतिमरुतमाकाशमुपरि मनोपिभ्रूमध्ये सकलमपि भित्त्वा कुलपथम् सहस्रारे पद्मे सह रहसि पत्या विहरसे सुधाधारासारैश्चरणैकणान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरभिरसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमध्युष्टवलयं स्वमात्मानं कृत्वा स्वभिषिकुलकुण्ठे कुवरिणीं. Thank you all.